क्या आप शत्रुओं से परेशान हैं? क्या आपके मन में हमेशा डर रहता है, हेजिटेशन रहती है, शर्म रहती है किसी भी काम को करने से? क्या आप शैतानी कृत्यों से परेशान हैं और इन सबसे पूरी तरह से मुक्ति चाहते हैं? तो अगले कुछ मिनट आपके जीवन को बदल देंगे। पेश है माँ डार्क रेड तारा का मंत्र। ये ऐसा प्रभावशाली मंत्र है जो हर तरह की नेगेटिविटी, शत्रुओं का खत्म करता है। आपके अंदर के डर, शर्म को खत्म कर आपको एक नया इंसान बनने में मदद करता है। प्रतिदिन इन मंत्रों को सुनिए और अपने जीवन को परिवर्तित करिए। ओम तारे तुत्तारे तुरे सर्वशत्रु मार्यै फट स्वाहा। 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 ओम तारे तुत्तारे तुरे सर्वशत्रु मार्यै। फट् स्वाहा। ओम तारे तुत्तारे तुरे सर्वशत्रु मार्यै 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 फट् स्वाहा। ओम तारे तुत्तारे तुरे सर्वशत्रु मार्यै। फट् स्वाहा। ओम तारे तुत्तारे तुरे सर्वशत्रु मार्यै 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 फट् स्वाहा।